వేదాలు చదివిన దాంతో సమానం. అఖండ దీప ప్రజ్వలన వాల్యానంద స్వామి గారు నిర్వహిస్తున్నారు. జయ శ్రీరామ్. जय बोलो हनुमान की, राम लक्ष्मण जानकी, जय बोलो हनुमान की, जय बोलो हनुमान की, राम लक्ष्मण जानकी, जय बोलो हनुमान की, राम लक्ष्मण जानकी, जय श्री राम, जय श्री राम। नमस्कार बृहस्पतिर्देवाहवान्तु यजमानं यथातो यानकानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ते प्रदक्षिणं पदे पदे पापोऽहं पापकर्मः आत्मा पापसम्भवः त्राहिमां कृपया देव शरणागतवत्सला यथा शरणनास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो गणाधिपः श्रीमहागणाधिपतये नमः। पादारविन्दयोः वेदोक्तसुमद्दिव्य आत्मप्रदक्षिणे नमस्कार ध्यानपूर्वक पुष्पकुसुमाञ्जलिं समर्पयामि। अक्षतले सुवर्ण नवरत्नगतजम्भागन्द्रपयामि अष्टयोः अर्घं समर्पयामि पादयोः पाद्यं समर्पयामि सत्तारमणिं समर्पयामि नीलदण्डे ओम अवहिष्टावयोपवः दानमूर्जे दधातमहिरणाय चक्षसे यावस्यपदमोरजः तस्य भावयतेहनः कुशलीर्वमात्रः तस्मारङ्गमामवशक्षयाय जन्मधः आपोदनयधा जनः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धातमणिं समर्पयामि ओम अक्षतलीश्वरम् अभिवस्त्राः पूजमानः వాళ్ళ ముగ్గురు ఇక్కడే ఉన్నారు. जय श्री राम। बीज उన్నారు